ॐ नमः शिवाय शिस्तोत्र रुद्राय शितिकण्ठाय सुरूपाय सुवर्चसे कपदिने करालाय हर्यक्ष्णीवरदाय च रुष्णे पुष्णे दशविदे देवानामदीपाय च शेम्या हरिनेत्राय स्थाणवे पुरुषाय च हरिकेशाय मुण्डाय क्रोधाय उत्तारणाय च भास्वराय सुतीर्थाय देवदेवाय रहसे उष्णिषिणे सुवर्त्राय पशुहस्ताय पार्शिणे हिरण्यबाहवेराजन्यग्राय पतये दिशाम् पशूनां पतये चैव भूतानां पतये नमः वृषाय मातृभक्ताय सेनान्ये मध्यमाय च महात्मने चङ्गाय सर्वाङ्गाय प्रमाथिने तथा रुद्राणी पतये पृथ्वी कृत्तिवाससे। कपालभूषिणे नित्यं सुवर्णं मुकुटाय च महादेवाय कृष्णाय त्र्यम्बकाय हराय च क्रोधनायानुशंसाय नृत्यमे बाहुशालिने दण्डिने द्रुत्ततपसे तथैवाक्रूरकर्मिणे सहस्रशिरसै चैव सहस्रचरणाय च विरूपाय सुरूपाय महारूपाय दंशिनेपिनाकिनं महादेवं महाभोगिनमव्ययं त्रिशूलपाणिं वरदं त्रम्बकं भुवनेश्वरं त्रिपुरघ्नं त्रिनयनं त्रिलोकेशं महोजसं प्रभवं सर्वभूतानां दातारं धरनिधरं ईशानं शङ्करं शरं शिवं विश्वेश्वरं भवं उमापतिं पशुपतिं विश्वरूपं महेश्वरम्